पुनः वदामि, चिन्ता करणीया नास्ति। यमलार्जुनभञ्जनवर्णनम्। मुदासुरौघैः समुदारसम्मदैः उदीर्य दामोदर इत्यभिष्टुतः मृदूदरस्वैरमुलूखले लगन् अदूरतो द्वौ ककुभा उदैक्षथ इति प्रथमः श्लोकः। मुदा सुरौघैः त्वम् उदारसम्मदैः उदीर्य दामोदर इति अभिष्टुतः मृदूदरः स्वैरम् उलूखले लगन् अदूरतः द्वौ ककुभौ उदैक्षत इति पदविभागः। कविः वर्णयन्नस्ति माता यशोदा भवन्तं बद्ध्वा गतवती। इदानीं भवतः उदरे रज्जुः अस्ति, उदरे दाम अस्ति। एतादृशं दामसहितं भवन्तं दृष्ट्वा देवाः सर्वेपि अत्यन्तं सन्तुष्टाः। अतः ते सुरौघाः, सुराणां समूहाः, सुरौघाः उदारसम्मदैः, अत्यन्तं तेषां सम्मदः जातः। मदः मतिहर्षे इति धातुः, तेषाम् आनन्दः जातः। उदारसम्मदाः ते पुनः मुदा, पुनः सन्तोषेण। मुत् शब्दस्यापि प्रीतिः हर्षः इत्येव अर्थः। मुदा सन्तोषेण दामोदर इति उदीर्य, भवान् वस्तुतः दामोदरः अस्ति। दाम उदरे यस्य सः दामोदरः, यस्य उदरे रज्जुः अस्ति सः दामोदरः। इदानीं माता भवन्तम् उदरे बद्धवती अस्ति, तस्मात् कारणात् त्वं तु वस्तुतः दामोदरः असि। अतः हे दामोदर इति वदन्तः ते भवन्तं स्तुतवन्तः। तैः देवैः त्वम् अभिष्टुतः, स्तुतः अभूत्। किमिति स्तुतः अभूत् इति चेत् दामोदरः इति। अत्र तु दामोदर इति सम्बोधनं। हे दामोदर, तैः त्वम् अभिष्टुतः अथवा दामोदरः इति उदीर्य उक्त्वा त्वम् अत्र अभिष्टुतः, स्तुतः अभवत्। वस्तुतः भवान् कीदृशः इति चेत् मृदूदरः। भवतः उदरम् अत्यन्तं मृदु अस्ति, इत्युक्ते एतादृशं बन्धनं सर्वं न सहते। कविः वदन्नस्ति मृदूदरः सन् भवान् स्वैरम् उलूखले लगन्। माता तु बद्धवती अस्ति, अतः इदानीं किमपि कर्तुं न शक्यते। तन्मध्ये एव स्वैरं, स्वैरं नाम यथा सुखम्, उलूकले लगन्, उलूखलं यदस्ति तत्रैव लग्नः भूत्वा, उदूकरे लगन्, लगन् लग्नः भूत्वा अदूरतः नाम समीपे एव द्वौ ककुभौ उदैक्षत। ककुभौ नाम वृक्षौ, तत्रापि अर्जुनवृक्षौ ककुभौ, तादृशौ द्वौ वृक्षौ अपश्यत्, भवान् अपश्यत्, त्वम् अपश्यः। अतः उदैक्षत, द्वौ ककुभौ उदैक्षत, त्वया दृष्टौ इत्यर्थः। ककुब् शब्दः अस्ति। ककुब्, ककुभौ, ककुभः इति भकारान्तः यः ककुब् शब्दः अस्ति तस्य शब्दस्य दिक् इत्यर्थः। पूर्वादिक् इत्यर्थे पूर्वा ककुब्, ककुप् इति शब्दस्य प्रयोगः अस्ति। किन्तु अत्र विद्यमानशब्दः ककुभशब्दः, अकारान्त पुल्लिङ्गशब्दः एषः ककुभशब्दः। ककुभशब्दः भकारान्त स्त्रीलिङ्गशब्दः, तस्य शब्दस्य दिक् इत्यर्थः
किन्तु अकारान्तपुल्लिङ्गः यः ककुभशब्दः अस्ति अस्य शब्दस्य वृक्षः अर्जुनवृक्षः इत्यर्थः। अतः भवान् यदा एवं बद्धः अभवत् तदा उलूकले लग्नः सन्नेव समीपे एव विद्यमानौ द्वौ अर्जुनवृक्षौ अपश्यत् भवान् इति श्लोकस्य तात्पर्यम्। तर्हि उदारसम्मदैः सुरौघैः मुदा दामोदर इति उदीर्य त्वम् अभिष्टुतः अभूः इति प्रथमं वाक्यं। द्वितीयं वाक्यं मृदूदरः त्वं स्वैरम् उलूखले लगन् अदूरतः एव द्वौ ककुभौ उदैक्षथ इति द्वितीयं वाक्यम्। आहत्य समीपे स्थितौ द्वौ अर्जुनवृक्षौ भवान् दृष्टवान् इति अस्य श्लोकस्य तात्पर्यम्। अग्रिमः श्लोकः अस्ति कुबेरसूनुर्नलकूबराभिदः परो मणिग्रीव इति प्रथां गतः महेशसेवाधिगता श्रियोन्मदौ चिरं किल त्वद्विमुखावखेलताम्। कुबेरसूनुः नलकूबराभिदः परः मणिग्रीवः इति प्रथां गतः महेशसेवाधिगतश्रिया उन्मदौ चिरं किल त्वद्विमुखौ अखेलताम् इति पदविभागः। तर्हि तत्र द्वौ अर्जुनवृक्षौ भगवता दृष्टौ अभूताम्। तौ च कौ वृक्षौ तयोः कथा इदानीं कथ्यते। कुबेरसूनुः दिक्पालस्य कुबेरस्य पुत्रः कुबेरसूनुः तस्य नाम नलकूबराभिदः। नलकूबरः इति तस्य अभिधा नाम अस्ति। नलकूबरनामकः कुबेरस्य कश्चन पुत्रः। तथैव अपरः अपि अस्ति। परः एव अपरः यस्य नाम मणिग्रीवः। एकः नलकूबरः अन्यः मणिकूबरः मणिग्रीवः इति द्वौ अपि प्रथां गतः प्रसिद्धिं गतौ एतौ। पृथक् पृथक् कथितमस्ति तस्मात् एकवचनं प्रयुक्तमस्ति। नलकूबरः इति एकः मणिग्रीवः इति परः। एवं तौ द्वौ प्रथां गतौ प्रसिद्धिं गतौ आस्ताम्। एतौ द्वौ अपि महेशसेवाधिगतश्रिया उन्मदौ महेशस्य सेवां कृतवन्तौ भगवतः शङ्करस्य सेवां कृतवन्तौ। तया सेवया श्रियम् अधिगतवन्तौ सम्पदं प्राप्तवन्तौ। अधिगत श्रीकौ अभूताम्। तस्मात् कारणात् एव तौ द्वौ अपि उन्मदौ जातौ मद भरितौ गर्वितौ आस्ताम्। महेशसेवाधिगतश्रिया महेशस्य सेवया या श्रीः अधिगता आसीत् तया श्रिया सम्पत्त्या एतौ द्वौ अपि उन्मदौ आस्ताम्। एतादृशौ तौ चिरं किल त्वद्विमुखौ अखेलताम्। दीर्घकालं यावत् त्वद्विषये तु विमुखौ एव अभवताम्। तद्विषये नाम भगवतः श्रीमन्नारायणस्य विष्णोः अथवा कृष्णस्य विषये विमुखौ भूत्वा तौ बहुकालपर्यन्तम् अखेलताम् इतस्ततः चलन्तौ आस्ताम्। ततः खेल् चलने इति धातुः अखेलताम् अक्रीडताम् इत्यपि अर्थः कथयितुं शक्यते। विशृङ्खलतया
इतस्ततः भ्रमणं कुर्वन्तौ आस्ताम् इति तात्पर्यं स्वीकर्तव्यम्। तर्हि कुबेरसूनुः नलकोबराभिदः एकः, परः मणिग्रीवः, अपरः मणिग्रीवः, एवं द्वौ अपि प्रथां गतौ, प्रथां गतः अपरः। महेशसेवाधिगतश्रिया, महेशस्य सेवया या सम्पत्तिः प्राप्ता आसीत् तया सम्पत्त्या उन्मदौ, मदं प्राप्तवन्तौ एतौ द्वौ अपि त्वद्विमुखौ सन्तौ, भवद्विमुखौ जातौ, चिरं कालं यावत् अखेलताम्, नाम खेलन्तौ क्रीडन्तौ भवन्तम् उपेक्षमाणौ त विहरन्तौ आस्ताम् इति तात्पर्यम्। ततः तृतीयश्लोकः। सुरापगायां किल तौ मदोत्कटौ, सुरापगायद्बहुयौवतावृतौ, विवाससौ केलिपरौ स नारदो, भवत्पदैकप्रवणो निरैक्षत। सुरापगायां किल तौ मदोत्कटौ, सुरापगायद्बहुयौवतावृतौ, एकः एव शब्दः। विवाससौ केलिपरौ सः नारदः, भवत्पदैकप्रवणः निरैक्षत। कदाचित् एतौ नलकोभरमणिग्रीवौ सुरापगायां स्नानं कुर्वन्तौ आस्ताम्। सुरापगा, सुरनदी, आकाशगंगा, देवगंगायां स्नानं कुर्वन्तौ आस्ताम्। सुरापगायां मदोत्कटौ सन्तौ, मदेन उत्कटौ जातौ, मदभरितौ जातौ, एतादृशौ सन्तौ तत्र सुरापगायद् बहुयौवनावृतौ, इदानीं ताभ्यां सह यौवतमपि अस्ति, युवतीनां समूहः यौवतम्, यौवतम् अस्ति। तच्च यौवतं किं कुर्वत् अस्ति इति चेत् गायत् अस्ति, अत्यन्तं सन्तोषेण गायत् यौवतम् अस्ति, युवतीनां समूहः अस्ति। किमर्थं तथा सन्तोषः इति चेत् सुरापः इत्युक्ते सः यौवतं नाम युवतिसमूहः सुरापः अस्ति, सुरां पीतवान् अस्ति, अतः सः सुरापः अस्ति, मद्यपः अस्ति। सुरापः अपि अस्ति, गायन्नपि अस्ति, तादृशः युवतिसमूहः। यौवतम् इति नपुंसकलिङ्गशब्दप्रयोगः कृतः अस्ति। तच्च यौवतं गायत् अपि अस्ति, सुरापम् अपि अस्ति। सुरापं नाम सुरां पिबति इति सुरापः पुल्लिङ्गे, सुरापं सुरापमपि अस्ति, गायत् अपि अस्ति, तादृशं बहुयौवतम् अस्ति, बहूनां युवतीनां समूहः अस्ति। तादृशसमूहेन आवृतौ तौ नलकोबरमणिग्रीवौ। अतः सुरापगायद्बहुयौवतावृतौ तौ नलकोबरमणिग्रीवौ मदोत्कटौ सन्तौ विवाससौ केलिपरौ आस्ताम्। विवाससौ वस्त्ररहितं, विवाससौ वस्त्ररहितौ भूत्वा केलिपरौ क्रीडापरौ आस्ताम्। तादृशौ नारदः कदाचित् निरैक्षत, दृष्टवान्। गङ्गानद्याः पार्श्वे एव मार्गः अस्ति, तेन मार्गेण नारदः गच्छन् आसीत्। तदा सः वस्तुतः भवत्पदैकप्रवणः, सः भवत्पदं प्रति गन्तुम् उद्युक्तः। भवत्पदं भवतः स्थानं, भगवतः विष्णोः स्थानं वैकुण्ठं प्रति, तत्रैव सः प्रवणः, प्रवणशब्दस्य दत्तहृदयः, दत्तदृष्टिः इति तात्पर्यं। ते मया
वैकुण्ठं प्रति गन्तव्यम् इति चिन्तयन् सः तत्रैव दत्तहृदयः सन् नारदमहर्षिः तेन मार्गेण गतवान्। पार्श्वे कोलाहलः श्रुतः, अतः सः एतं समूहमपि दृष्टवान्। अतः पुनः वदामि, कदाचित् सुरापगायां गङ्गानद्यां तौ नाम नलकूबरमणिग्रीवौ मदोत्कटौ सन्तौ सुरापगायद् बहु यौवतावृतौ सुरां पीतवत् गायत् च यत् बहु यौवतम् अस्ति तादृशयौवतेन आवृतौ सन्तौ विवाससौ सन्तौ वस्त्ररहितौ सन्तौ केलिपरौ सन्तौ क्रीडापरौ च सन्तौ तौ द्वितीया विभक्ति द्विवचनमस्ति एतत् तादृशौ नारदः निरैक्षत। नारदः दृष्टवान्। कीदृशः नारदः इति चेत् भवत्पदैकप्रवणः। भवत्पदे भवतः स्थाने एव दत्तहृदयः नारदः तौ निरैक्षत दृष्टवान्। भगवन्तम् उद्दिश्य कथयति, अतः भवत्पदैकप्रवणः नारदः निरैक्षत। अत्र स्मर्तव्यं सुरापगायामिति एकः शब्दः अस्ति, पुनः सुरापगायद् बहु यौवतावृतौ इति समानः शब्दः पुनः प्रयुक्तः अस्ति, किन्तु अर्थः भिन्नः स्मरणीयः। अग्रिमः श्लोकः। भिया प्रियालोकमुपात्तवाससं पुरो निरीक्ष्यापि मदान्धचेतसौ इमो भवद्भक्त्युपशान्तिसिद्धये मुनिर्जगौ शान्तिमृते कुतः सुखम्। भिया प्रियालोकम् उपात्तवाससं पुरः निरीक्ष्य अपि मदान्धचेतसौ इमौ भवद्भक्त्युपशान्तिसिद्धये मुनिः जगौ शान्तिं ऋते कुतः सुखम् इति पदविभागः। नारदः तेन मार्गेण गतवान्। कोलाहलं श्रुत्वा सः अत्र दृष्टिं प्रसारितवान्। यदा नारदेन सर्वे दृष्टाः अभवन् तदा प्रियालोकं यदस्ति, प्रियालोकं प्रियाणां लोकः प्रियालोकः, नलकोबरमणिग्रीवयोः प्रियाः याः आसन् महिलाः तासां लोकः यः आसीत्, प्रियालोकः यः आसीत्, सः प्रियालोकः भीत्या उपात्तवासाः अभवत्। ते वस्त्रं गृहीतवत्यः। निर्वस्त्राः सत्यः अथवा अल्पवस्त्राः सत्यः क्रीडन्त्यः आसन् सर्वेपि। यदा नारदं दृष्टवत्यः तदा ताः सर्वाः भीत्या उपात्तवाससः अभवन्, गृहीतवस्त्राः अभवन् सर्वेपि, सर्वाः अपि। भिया प्रियालोकम् उपात्तवाससं पुरः निरीक्ष्य, तादृशं गृहीतवस्त्रं जनं पुरतः निरीक्ष्यापि मदान्धचेतसौ इमौ, इमौ नाम एतौ, एतौ नाम नलकूबरः मणिग्रीवश्च यौ इदानीमत्र वृक्षरूपेण स्तः, एतौ मदान्धचेतसौ आस्ताम्, एतौ भवद्भक्त्युपशान्तिसिद्धये मुनिः जगौ। तदा मुनिः किं कृतवान् इति चेत् एतयोः हृदये अपि भवद्विषयकभक्तिः भवतु, भवद्भक्तिः भवतु, तथैव उपशान्तिरपि सिद्धा भवतु। उपशान्तिः नाम
अन्येभ्यः विषयेभ्यः उपशान्तिः नाम विरक्तिः भवतु केवलं भवतः विषये एव भक्तिः सिद्धा भवतु अन्यबाह्येभ्यः विषयेभ्यः उपशान्तिः सिद्धा भवतु इति तदर्थं भवद्भक्त्युपशान्तिसिद्धये इमौ मुनिः जगौ मुनिः एतौ द्वौ अपि शप्तवान् इति एकं वाक्यं समाप्तं। द्वितीयं वाक्यमस्ति शान्तिं मृते कुतः सुखम् इत्युक्ते नारदः एतयोः कृतेपि सुखं दापयितुम् इच्छति किन्तु सुखं तदा सिद्धं भवति यदा एताभ्यां शान्तिः प्राप्यते। शान्तिं मृते सुखं कुतः सिद्धं भवति अतः अनयोः शान्तिं प्रापयितुमेव सः एवं शापं दत्तवान् इति कविः कल्पनां करोति। आहत्य श्लोके वाक्यद्वयमस्ति। प्रथमं वाक्यम् एवमस्ति भिया उपात्तवाससं प्रियालोकं पुरः निरीक्ष्य अपि इमौ मदान्धचेतसौ भवद्भक्त्युपशान्तिसिद्धये मुनिः जगौ शान्तिं मृते सुखं कुतः। अत्र जगौ इति क्रियापदमस्ति। शप्तवान् इति अर्थः मया उक्तः अस्ति। वस्तुतः धातुः अस्ति गै शब्दे गायति इति शब्दः अस्ति तस्य एव लिट्लकारे रूपं भवति जगौ गीतवान् इत्यर्थः। अत्र तु तात्पर्यशः शप्तवान् इति तात्पर्यम्। अतः नारदः एतौ द्वौ तदा शप्तवान्। किमर्थं शप्तवान् इति चेत् अन्ततो गत्वा भवद्भक्त्युपशान्तिसिद्धये एव शप्तवान्। तयोः अन्तरङ्गे भवतः विषये भक्तिः उत्पन्ना भवतु तथैव उपशान्तिः उपशान्तिः नाम अन्येभ्यः विषयेभ्यः उपशान्तिः विरक्तिः सा च सिद्धा भवतु इति तदर्थमेव एतौ द्वौ सः जगौ शप्तवान् इति तात्पर्यम्।